सर्वमङ्गलमाङ्गल्य सर्वकारणकारणं सर्वदेववरशाङ्गी बीजपूरी गदाधरः शुभाङ्गो लोकसारङ्गस् सुतुन्तस्तं तु वर्धनः किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः इक्षुचापधरशूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलश्चालि मञ्जरीभृत्स्वदन्तभृत् कल्पवल्लिधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान् मुद्गरायुधः पूर्णपात्री कम्बुधरो विद्रुताङ्कुशमूलकः करस्ताम्रफलश्च्यूत कलिकाभृत्कुठारवान् पुष्करस्तस्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरीनाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रमेशपूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराह वामाङ्गो रतिकन्दर्पपश्चिमः आमोदमोदजननः सप्रमोदप्रमोदनः संवर्धितमहावृद्धिसिद्धिप्रवर्धनः दन्तसौमुख्यसुमुख कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रि कृतवैमुख्यदुर्मुखः विघ्नसम्पल्लवः पद्मः सर्वोन्नतमदद्रवः विघ्नकृन्निम्नचरणो द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डनः कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः वसुधारमदोन्नादो महाशङ्खनिधिप्रियः नमद्वसुमतीमाली महापद्मनिधिः प्रभुः सर्वसद्गुरुसंसेव्यः शोचिष्केशरदाश्रयः ईशानमूर्धा देवेन्द्रशिखः पवननन्दनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वधृक् ऐरावतादिसर्वाशा वारणो वारणप्रियः वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः जया जय परिकरो विजया विजयावहः अजयाचितपादाब्जो नित्यानन्दवनस्थितः विलासिनी कृतोल्लासशौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः ज्ञानाश्रयक्रियाधार इच्छाशक्तिनिषेवितः सुभगा संश्रितपदो ललिता ललिताश्रयः कामिनी पालनः कामकामिनी केलिलालितः सरस्वत्याश्रयो गौरीनन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः।